अथ सरस्वती विश्वजय कवचम् श्रीगणेशाय नमः। शृणुवत्स प्रवक्ष्यामि कवचम् सर्वकामदम् श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले। अतीव गोपनीयञ्च कल्पवृक्षसमं परम् अश्रुताद्भुतमन्त्राणां समूहश्च समन्वितम् यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः यद्धृत्वा पठनाद् ब्रह्मा बुद्धिमान् च बृहस्पतिः पठनात् धारणात् वाग्मीकवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सर्वपूजितः प्रणादो गौतमः कण्वः पाणिनिः शाकटायनः ग्रन्थञ्चकार यद्धृत्वा दक्षः कात्यायनः स्वयम् धृत्वा वेदविभागञ्च पुराणान्यखिलानि च चकारलीलामात्रेण कृष्णद्वैपायन स्वयम् शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्च कारसः ऋष्यशृङ्गो भरद्वाजश्चास्तिको देवलस्तथा जैगीलव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेव प्रजापतिः स्वयं छन्दश्च बृहती देवता शारदा च सा सर्वतत्त्वपरिज्ञाने सर्वार्थसाधनेषु च कवितासु च सर्वासु विनियोगः प्रकीर्तितः सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ॐ सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम् ॐ श्रीं ह्रीं भारत्यै स्वाहा नेत्रयुग्मं सदावतु ऐं ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वतोवतु ॐ ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा ओष्ठं सदावतु ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिं सदावतु ॐमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु
स्कन्धौ मे श्रीः सदावतु। ॐ श्रीं विद्याधिष्ठातृदेव्यै स्वाहा, वक्षः सदावतु। ॐ ह्रीं विद्यास्वरूपायै स्वाहा, मे पातु नाभिकाम्। ॐ क्लीं ह्रीं वाण्यै स्वाहेति मम हस्तौ सदावतु। ॐ सर्ववर्णात्मिकायै स्वाहा, पदयुग्मं सदावतु। ॐ वागधिष्ठातृदेव्यै स्वाहा, सर्वं सदावतु। सर्वकण्ठवासिन्यै स्वाहा, प्राच्यां सदावतु। ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु। ॐ ऐं ह्रीं क्लीं सरस्वत्यै बुद्धिजनन्यै स्वाहा, सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु। ऐं ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्ये मे सदावतु। कविजिह्वाग्रवासिन्यै स्वाहा, मां वारुणेवतु। सर्वाम्बिकायै स्वाहा, वायव्ये मां सदावतु। ॐ ऐं श्रीं गद्यपद्यनिवासिन्यै स्वाहा, मामुत्तरेवतु। ऐं सर्वशास्त्रवासिन्यै स्वाहेशान्यै सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा, चूर्ध्वं सदावतु। ऐं ह्रीं पुस्तकवासिन्यै स्वाहाधो मां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा, मां सर्वतोवतु। इति ते कथितं विप्रब्रह्ममन्त्रौघविग्रहम्, इदं विश्वजयं नाम कवचं ब्रह्मरूपकम्। पुराश्रुतं धर्मवक्त्रात् पर्वते गन्धमादने, तव स्नेहात्मया ख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च विधिवत् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवत् भूम्यै कवचं धारयेत् सुधीः। पञ्चलक्षजपेनैव सिद्धन्तु कवचं भवेत्। यदि स्यात् सिद्धकवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत्। शक्नोति सर्वं जेतुं च कवचस्य प्रसादतः। इति श्री ब्रह्मवैवर्तपुराणान्तर्गत
प्रकृतिखण्डे चतुर्थाध्याये सरस्वती विश्वविजयकवचम् सम्पूर्णम्।